देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिः ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। ॐ श्री विष्णवे नमः। ॐ श्री परमात्मने नमः। श्री विष्णु सहस्रनाम स्तोत्रम् यस्य स्मरणमात्रेण जन्म संसार बन्धनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभविष्णवे। नमः समस्तभूतानां आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। वैश्यमुपायनौ उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः योधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं वापेकं परायणम् अस्तुवन्तः कं कमर्चन्तः प्राप्नुयुर्मानवाः शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन् मुच्यते जन्तुर्जन्म संसार बन्धनात्। भीष्म उवाच जगत्प्रभुं देवदेवं अनन्तं पुरुषोत्तमं अस्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। तामेव चार्चयन् नित्यं भक्त्या पुरुषम् अव्ययम् ध्यायन् अस्तुवन् नमस्यंश्च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षम् अस्तुवन् नित्यं सर्वदुःखादिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एकमे सर्वधर्माणां धर्मः अधिकतमो मतः जदभक्त्या पुण्डरीकाक्षम् अस्तवैरर्चन्नरः सदा। परमं जो महत्तेजः परमं जो महत्तपः परमं जो महद्ब्रह्म परमं जः परायणम्। पवित्राणाम पवित्रं जो मंगलानाम च मंगलम्। दैवतं देवतानां च भूतानां जः अव्ययः पिता यतः सर्वाणि भूतानि भवन्त्यादि युगागमे। यस्मिंश्च प्रलयं जानति पुनरेव युगक्षये। तस्य लोका प्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम्। जानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ॐ विश्वं विष्णुर्बखत्कारो भूतभव्य भवत् प्रभुः भूतकृत भूतभृद्भावो पूतात्मा भूतभावनः। पूतात्मा परमात्मा च मुक्तानां परमां गतिः। अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च। योगो योगविदां नेता प्रधान पुरुषेश्वरः नारसिंहः वपुः श्रीमान् केशवः पुरुषोत्तमः। सर्वः शर्वः शिवः अस्थाणुर्भूतादिर्निधिरव्ययः शंभो भावनो भर्ता प्रभवः प्रभुरीश्वरः
स्वयंभू शंभुरादित्यः पुष्कराक्षो महास्वनः अनादि निधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभः अमरः प्रभुः विश्वकर्मा मनुः त्वष्टा अस्थविष्ठः अस्थविरो ध्रुवः आग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतरदनः प्रभुश्रीककुब्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधरसः कृत्यज्ञः प्रीतिरात्मवान् शूरेशः शरणं शरम विश्वरेता प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धि सर्वादिरच्युतः वृषाक परिमेयात्मा सर्वयोगा विनिःसृतः वसुर्वसुमनः सत्यः समात्मा संमिता समः अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रूर् विश्वयोनिः शुचिस्रवाः अमृतः शाश्वतः अस्थाणुर् बारारोहो महातपः सर्वगः सर्वविद्भानुर् विश्वक्सेनो जनार्दनः वेदो वेदविदभ्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्बाहुश्चतुर्दश अष्टश्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनि पुनर्वसुः उपेन्द्रो वामनः प्रांशुर् अमोघः शुचिरुर्जितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः विद्यो विद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् मे आत्मा महाद्रिध्रिका महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः अनिरुद्धासुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः आमृत्युः सर्वदिक्सिंहः सङ्घाता सन्धिमान् स्थिरः अजो दुर्मर्शनः शास्ता विस्तृतात्मा सुरारिः गुरु गुरुत्तमो धाम सत्य सत्य पराक्रमः निमिखो निमिखः स्रग्वी वाचस्पति रुदारधि अग्रणी ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात आवर्तनो निवृतात्मा संवृत संप्रमर्दनः अहः समवर्तको वहनीर् अनिलो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वधृग् विश्वभुग् विभुः सत्कर्ता सत्कृता साधुर् जहनुर्नारायणो नरः असंख्येयो अप्रमेयात्मा विशिष्ट शिष्टकृत शुचिः सिद्धार्थ सिद्ध संकल्पः सिद्धिदा सिद्धि साधनः वृखाहि वृखभो विष्णुर् वृख पर्वा वृखोधरः वर्धनो वर्धमानश्च विविक्ता सूतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिपीविष्टः प्रकाशनः ओजस्त्यजो द्युतिधरः प्रकाशात्मा प्रतापनः रिद्धः अस्पष्टाक्षरो मन्त्रश्चन्द्राशुर्भास्करद्युतिः अमृतांशुद्भो भानुः शशिबिन्दुः सुरेश्वरः औषधं जगतः सेतु सत्यधर्म पराक्रमः भूतभव्य भवन्नाथः पवनः पावनो नलः कामः कामकृतकान्तः कामः कामप्रदः प्रभुः युगादिकृत युगावरतो नैकमायो महासनः अदृश्यो अव्यक्तरूपश्च सहस्रजित अनन्तजित इष्टो विशिष्टः शिष्टेष्टः श्रीखण्डी नूखो वृखः क्रोधः क्रोधकृतकर्ता विश्वबाहु महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपां निधिरधिष्ठानम् अप्रमतः प्रतिष्ठितः अस्कन्धः अस्कन्धधरो धुर्यो वरदो वायुवाहनः वासुदेव बृहद्भानुर् आदिदेव पुरन्दरः अशोकस्तारणस्तारः शूरः सौरजनेश्वरः अनुकूलः सदावर्तः पद्मी पद्मनिवेक्षणः पद्मनाभः अरविन्दाक्षः
पद्मगर्भ शरीरभृत महरिद्धिरिद्धो वृद्धात्मा महाक्षो गरुरध्वजः अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षणयो लक्ष्मीवान् सिमितञ्जयः वीक्षरोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवानमितासनः उद्भवः क्षोभनो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानः अस्थानदो ध्रुवः परिद्धि परम् अस्पष्टः तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः अस्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थो अनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णः अस्थविष्ठो भूर्धर्मयूपो महामखः नक्षत्रनेमि नक्षत्री क्षमः क्षामः समीहनः यज्ञो युज्यो महेज्यश्च क्रतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रता सुमुखा सूक्ष्मः सुघोषः सुखदा सुहृता मनोहरो जिता क्रोधो वीरबाहुर्विदारणः स्वापनः स्वावसो व्यापी नैकात्मा नैककर्मकृत वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुभ धर्मकृत धर्मी सदसतक्षरम् अक्षरम् अविज्ञाता सहंसांशुर्विधाता कीतलक्षणः गभस्ति नीमि सत्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमपो अमृतपः सोमः पुरुजितः पुरुषोत्तमः विनियोजयः सत्यसंघो दाशार्हः सात्वतां पतिः जीवो विनीता साक्षी मुकुन्दो अमितविक्रमः अम्भो निधिरनन्तात्मा महोदधि संयुक्तकः अजो महारः स्वाभाव्यो जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदनीपति त्रिपदश्री दशाध्यक्षो महाशृङ्गः कृतान्तकृत महावराहो गोविन्दः शूषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदाः स्वाङ्गोजितः कृष्णो दृढ शङ्कर्षण अच्युतः वर्णो वाग्नो वृक्षः पुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्य सहिष्णुर्गतिसत्तमः सुधन्वाखण्डपरशुर्दारुणो द्रविणप्रदः दिविस्पृक् सर्वदृग्व्यासो वाचस्पतिरयो निजः त्रिसामा सामगः सामा निर्वाणं भेखदम्भिका सन्न्यासाकृत शमः शान्तो निष्ठा शान्तिः परायणम् शुभांगः शान्तिदः स्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ति निवृतात्मा संक्षिप्ता क्षेमकृत शिवः
श्रीवत्सवक्षाः श्रीवासः श्रीपति श्रीमताम्बरः श्रीधः श्रीशः श्रीनिवासः श्रीनिधि श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः स्वच्छः शृङ्गः सतानन्दो नन्दिर्ज्योति गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिर्छिन्न संशयः उदीर्णः सर्वतश्चक्षुर अनिशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिस्मान् अर्चिता कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो अप्रतिरथः प्रद्युम्नो अमितविक्रमः कालनेमी निहावीरः शौरी शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपालः कामी कान्तः कृतागमः अनिर्देश्य वपुर्विष्णुर्वीरो अनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत ब्रह्म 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 विवर्धनः ब्रह्मविद् ब्राह्मणो ब्राह्मी ब्राह्मज्ञो ब्राह्मण प्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाकर्तुर्महायज्वा महायज्ञो महाहविः अस्तव्यः अस्तव प्रियः अस्तोत्रम् अस्तुतिः अस्तोतारण प्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुरवसुमनां हविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्यपरायणः सूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासुनिलयो नलः दर्पः दर्पदो दृप्तो दुर्धरो अथ अपराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः एको नैकः शवः कः किं जत तत् पदमनौत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः भीष्मः शून्यो धृताशीरश्चलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधिक सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजो वृषोद्युतिधरः सर्वशस्त्राभृताम्बरः प्राग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्ति चतुर्बाहु चतुर्बाहुश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेद विदेकपात् क्षमावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभांगो लोकसारंगः सुतन्तुः तन्तुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्वभागीश्वरेश्वरः महाहीदो महागरतो महाभूतो महानिधि कुमुदः कुन्दरः कुन्दः प्रजनयः पावनो नीलः अमृतासो अमृतवपुः सर्वज्ञ सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजित शत्रुतापनः न्यग्रोधः उदुम्बरो अश्वत्थश्चाणुरान्ध्रनिषूदनः सहस्रार्ची सप्तजीवः सप्तैधाः सप्तवाहनः अमूर्तिरनघः अचिन्त्यो भयक्रीडा भयनाशनः अणुर्बृहत् कृशः अस्थूलो गुणभृन्निर्गुणो महान् अधृता स्वास्य
प्रागवंशो वंशवर्धनः भारभृत कथितो योगी योगीशः सर्वकामदः आश्रमः श्रमणः क्षामः शूपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियाहुरः प्रियकृत प्रीतिवर्धनः विहाय स गतिर्ज्योतिः सुरुचिर्हुत भुग्विभुः रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो हुत भुवभोक्ता सुखदो नैकयोग्रदः अनिर्विण्णः सदा महर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरप्ययः स्वस्तिदः स्वस्तिकृत स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः आरौद्रः कुण्डली चक्री विक्रम्युर्जित शासनः शब्दादिगः शब्दातिगः शब्दसः शिशिरः सर्वरीकरः आक्रूरापेशलो दक्षो दक्षिणः क्षमिनाम्बरः विद्वत्तमो वित्तभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपो अनन्तश्रीर्जितमन्युर्भयापहः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजनमादिर्भीमो भीमा पराक्रमः आधार निलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगः शतपथाचारः प्राणदः प्रणवः पणः प्रमाणं प्राणनिलयः प्राणभृत प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवः स्वस्तनुस्तारः सविता प्रपितामहः यज्ञो यज्ञापतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद् यज्ञकृत यज्ञी यज्ञभुग् यज्ञसाधनः यज्ञान्तकृत यज्ञगुह्यम् अन्नम् अन्नाद एव च आत्मयोनिः स्वयं जातो वैखानः शामगायनः देवकी नन्दनः स्रष्टा क्षितिसः पापनाशनः शङ्खभृन्नन्दकी चक्री सारङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्य सर्वप्रहरणायुधः ॐ नमः सर्वप्रहरणायुध ॐ नमः इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्ना सहस्रं दिव्यानाम् अशेषेण परकीर्तितम् जायिदं शृणुयात् नित्यं यश्चापि परिकीर्तयेत् न अशुभं प्रापुण्यात् किञ्चित् सोमूत्रे च मानवः वेदान्तगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धः स्यात् शूद्रः सुखमवापुण्यात् धर्मार्थी प्रापुण्यात् धर्मम् अर्थार्थिं च अर्थमापुण्यात् कामान् वापुण्यात् कामी प्रजार्थिं प्रापुण्यात् प्रजाम् भक्तिमान् च सदोत्थाय शुचिः तद्गतमानसः सहस्रं वासुदेवस्य नाम्ना एतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगो दूतिमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान् मुच्येत भीतस्तु मुच्येतापन्न आपदः दुर्गाण्यति तरत्यासु पुरुषः पुरुषोत्तमम्
अस्तुवन्नाम सहस्रेण नित्यं भक्ति समन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवापरायणः सर्वपाप विशुद्धात्मा जाति ब्रह्म सनातनं न वासुदेव भक्तानाम् अशुभं विद्यते क्वचिद् जन्म मृत्यु जरा व्याधि भयं नैवोपजायते इमं मस्तवं मधीयानः श्रद्धा भक्ति समन्वितः युज्येतात्मा सुख शांति श्रीधृति अस्मृति कीर्तिभिः न क्रोधो न च मार्तस्य न लोभो न अशुभा मतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्यौः चन्द्रार्कनक्षत्रा खं दिशो भूर्महो दधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः ससूरासुरगन्धर्वं सयक्षोरागराक्षसं जगदवसे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजो बलं धृतिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानाम् आचारः प्रथमं परिकल्पते आचारः प्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि धातवः जंगमा जंगमं चेदं जगन्नारायणो भवम् योगो ज्ञानं तथा साख्यं विद्याः शिल्पादिकर्म च वेदाः शास्त्राणि विज्ञानम् एतत् सर्वजनार्दनात् एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः त्रिलोकान् व्याप्य भूतात्मा भुक्ते विश्वभुगव्ययः इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितं पठेत ज इच्छेत पुरुषः श्रेयः प्राप्तुं सुखानि च विश्वेश्वरं मजं देवं जगतः प्रभवाप्ययं भजन्ते जे पुष्कराक्षं न ते जानन्ति पराभवम् ओम श्री महाभारते शतसाहस्रयां संहितायां वैयासिक्यम् अनुशासनिके पर्वणि भीष्म युधिष्ठिर संवादे श्री विष्णुर्दिव्य सहस्रनाम स्तोत्रम् ओम तत्सत्।